श्री नीलसरस्वती स्तोत्रम्। घोररूपे महारावे सर्वशत्रुभयङ्करी, भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते, जाड्या पापहरे देवी त्राहि मां शरणागतम्। जटाजूटा समायुक्ते लोलजिह्वान्तकारिणी, धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते, सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला, मूढतां हर मे देवी त्राहि मां शरणागतम्। ह्रूं ह्रूं करमये देवी बलिहोमप्रिये नमः, उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देवि मे, मूढत्वं च हरेर्देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्वा वन्दिते करुणामयी, तारे तारधीनाथास्ये त्राहि मां शरणागतम्। अष्टम्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः, षण्मासैः सिद्धिमाप्नोति नात्र कार्या विचारणा। मोक्षार्थी लभते मोक्षं, धनार्थी लभते धनम्, विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः, तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये दाने तथा भये, य इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति श्रीनीलसरस्वती स्तोत्रम्।